राहुग्रहः ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत आयङ्गौ पृश्निरक्रमेदशनं हातरं पुनः पितरौ च प्रयं शुभः नमो अस्तु सर्पेभ्यो ये के च पृथिवी मनो ये अन्तरिक्षे ये दिवि तेभ्यः सर्पेभ्यो नमः। ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत ॐ वृत ॐ विष्णवे नमः। ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत ॐ कयानश्चित्र अभवत् रोति सदा वृथः सखा कयासचेष्टया वृत आयङ्गौ पृश्निरक्रमेदशनं मातरं पुनः
पितरं च प्रयं सुवः नमो अस्तु सर्पेभ्यो ये के च पृथिवी मनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः यजमानानां श्रीमन्तः सर्वेषां सर्वगोत्रुभ्यः सर्वनामधेयेभ्यः सर्वनामधेयवत्याः क्षेम स्थैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्धिः अस्तु धर्म अर्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थः सिद्धिः अस्तु संपूर्ण शरीर आरोग्यता फल सिद्धिः अस्तु शिरः संबंधित बाधा निवृत्तिः अस्तु कंठ संबंधित बाधा निवृत्तिः अस्तु उदर संबंधित बाधा निवृत्तिः अस्तु राहुग्रह अनुग्रह राहुग्रह दोष परिहारः अस्तु राहुग्रह अनुग्रह फल प्रसादः सिद्धिः अस्तु इष्टकाम्यार्थ फल सिद्धिः अस्तु